नमस्सर्वेभ्यः। अस्माभिः हलसन्धिप्रकरणस्य छत्वसन्धिप्रकारः समापितः। अधुना अनुस्वारविषयकसूत्राणि तत्र वर्तन्ते, तेषां विचारः क्रियते। चत्वारि मुख्यानि सूत्राणि तत्र भविष्यन्ति, येन प्रथममोनुस्वारः तथा नश्चापदान्तस्य झलि इति सूत्रद्वयेन तत्र अनुस्वारः भविष्यति। यदि पदान्ते मकारः वर्तते अथवा अपदान्तनकारः मकारः वर्तते, यदा अनुस्वारः भवति तदा तस्यैव अनुस्वारस्य परसवर्णः आदेशः भविष्यति। तेषां विषये किञ्चित् इदं प्रकरणं मोनुस्वारप्रकरणम् अथवा अनुस्वारप्रकरणम् इति वक्तुं शक्यते। पुनः किमागतं तदेव। प्रथमं सूत्रम् अस्माभिः पठितं, तत् पुनः दर्शयामि। मोनुस्वारः इति सूत्रं, तस्य अर्थः कः? मः इति षष्ठीविभक्ति एकवचनम् अस्ति। नाम किं? मकारस्य स्थाने इति तस्य अर्थः। यदा यदा सूत्रे षष्ठ्यन्तपदं भवति तत् स्थानी भवति। स्थानी नाम किं? यत्र आदेशः भवति, यत्र आगमः भवति, तत् स्थानम्। अत्र मकारस्य स्थाने कः आदेशः भवति इति चेत् अनुस्वारः। आदेशः कः? आदेशः शत्रुवद् भवति। यः यत् स्थाने वर्तते तं निष्कासयति, तस्य स्थाने उपविशति। अनुस्वारः अधुना मकारं निष्कासयति, रिमूव् करोति, तस्य स्थाने स्वयमेव उपविशति। नाम किं? यदि पदस्य अन्ते यदि मकारः वर्तते, तस्य मकारस्य स्थाने अनुस्वारः आदेशरूपेण आगच्छति, तत्र स्वयमेव उपविशति। उदाहरणं किं? तैः प्रदत्तम् एव, हरिं वन्दे इति उदाहरणम्। अत्र उदाहरणं प्रदत्तं, हरिं वन्दे। हरिम् इति पदमासीत्, सुप्तिङन्तं पदम् इति सूत्रेण तस्य पदसंज्ञा वर्तते। सुबन्तत्वात् तस्य पदसंज्ञा अस्ति। पदस्य अन्ते मकारः आसीत्, तत्र मकारः लेखनीयः, अत्र तु न लिखितः, यतोहि अन्तिमं रूपं तैः प्रदत्तं। तस्य मकारस्य किम् अभूत्? अनुस्वारः अभूत्। किन्तु कदा भवति? निमित्तं किं स्यात्? उच्यते हलि। हलि नाम किं? हल प्रत्याहार परे सति। Those who doesn't know what is hal pratyahar, please follow the Maheshwara Sutrani. Once you can memorize I, un, ril, rik, e, ong, I, ouch, hayavarat. Hayavarat beginning with ha, you have to continue till lakara comes, like hayavarat, लन, यमंगणनम, जभय, घड़दश, जबगड़दश, खपचटत चटतौ, कपय, शशसर, हल. So beginning with ha, ends with la, hal. Okay. So all vyanjanas or consonants are covered in this hal pratyahar. Okay. So whenever there is a makara followed by any vyanjana, it will change into anuswara. That is the simple meaning of monuswara sandhi. Okay. So same, this maha means what? Maha is षष्ठी विभक्त्यंत रूपम अस्ति, एकवचनम अस्ति। षष्ठी विभक्ति एकवचनम, like जगतः और भूभृतः, whatever word. तस्य एव अर्थः कृतः मान्तस्य पदस्य. How to get the सूत्रार्थ from sutra? Alright, if there is a षष्ठी vibhakti, we can make it mantasya padasya in simple words, right? Similarly, anuswara is anuswara adeshah, we can write, but anuswara is simple, so I didn't put any word in front of that, and they also didn't. So anuswara prathama vibhakti ekvachanam, right? Then they have used the word padasya. So what does pada means? We have studied a sutra in Saujnya Prakaranam, suptingantam padam. शुभ अंतम यस्य भवति, तिंग प्रत्ययाः यस्य अन्ते भवन्ति,
तत्पदं सुबन्त तत्पद इति संज्ञया ज्ञायते। हरिम् इत्यत्र अम् इति प्रत्ययः वर्तते इति कृत्वा तस्य पदसंज्ञा अस्ति। अस्तु, अधुना एतदेव शार्ट् मध्ये अत्र प्रदर्श्यते। सूत्रार्थः कथं? यदि पदस्य अन्ते मकारः वर्तते, पदान्ते यदि मकारः, मान्तस्य पदस्य नाम किं? यदि पदान्ते मकारः अस्ति, षष्ठी विभक्ति, अस्य स्थाने आदेशः भवितुम् अर्हति। कदा भविष्यति? निमित्तं किम्? आदेशकरणार्थं तत्र किमपि निमित्तम् आवश्यकं चेत् निमित्तं किं? यत्र यत्र सूत्रे सप्तमी विभक्त्यन्तं पदं भवति तत् निमित्तं भवति, परनिमित्तम्। अत्र हलि इति उक्तत्वात् हल् इति परनिमित्तं वर्तते इति कृत्वा किं भवति? अनुस्वारः आदेशरूपेण तत्र भवति। कस्य स्थाने? मान्ते पदान्ते यः मकारः तस्य स्थाने इति स्पष्टम्। उदाहरणं हरिं वन्दे, इट विल बिकम हरिं वन्दे। सेम उच्चारणम इज सेम, बट that makara changes into anuswara, that's it. Gruham gacchati, anyad. So this is nitya sandhi prakarah. You have to do anuswara when it is makara is followed by hal varna. You cannot say are no, I will write here makara only, it will be ashuddha. Okay, gruham gacchati, if you write that way it will be ashuddha prayoga. Whenever there is a sanhita, you have to do sandhi. Gruham agacchati, this is not correct prayoga. Why? Because that here anuswara will not happen. Why? Because it is not followed by hali. Vyanjanas is not there, so it won't change into anuswara. Makara will not change into anuswara. Similarly, you cannot write any word anuswara at the end of pada. Like a gruham is a padam, and if there is no hal varna in front of that makara will not change into anuswara. So that is simple. Okay. Now, similar sutra is there. Previous sutra, Monuswara sutra, was regarding padanta. Makara should be at the end of pada. Now this sutra is little bit it changes. Let's read the sutra. Nascha padantasya jhali iti sutram. Sutrartah kaha? Nasya masya cha अपदान्तस्य झलि अनुस्वारः। लघु सिद्धांत कौमुदौ संधिं कृत्वा सूत्रार्थः प्रदत्तः वर्तते। नस्य मस्य चापदान्तस्य झल्यनुस्वारः इति स्यात् तत्र। अस्तु, अधुना सूत्रमस्ति नश्चापदान्तस्य झलि चेत् अत्र नः इति पदं वर्तते, च इति पदं वर्तते। अयं मकारः मह कुतः आगतः इति प्रश्नः स्यात्। अनुस्वारः इति पदं कुतः आगतः इति पदं कुतः आगतम् इति प्रश्नः स्यात् चेत् तस्य कृते अयं क्रमः वर्तते। एतेषां सूत्रद्वयोः अधिकारः तु वर्तते एव। ततः मोनुस्वारः इत्यस्मात् सूत्रात् अत्र मह इति पदम् अनुवर्तते, तस्य एव अर्थः भवति मकारस्य अथवा मस्य। नकारस्य मकारस्य च नाम यदि अपदान्त अ इति मुख्यमः पदान्त न अपदान्त यदि नकारः वर्तते मकारः वर्तते तस्य अनन्तरम् अत्र निमित्तम् अपि चेञ्ज् अभूत्, परिवर्तितम्। अत्र किं निमित्तं? झल्। झल् नाम किं? प्रत्येकवर्गस्य चतुर्थः वर्णः, प्रत्येकवर्गस्य तृतीयवर्णः, प्रत्येकवर्गस्य द्वितीयः, प्रथमः तथा षषसः। नाम तत्र प्रत्येकवर्गस्य चतुर्थः, तृतीयः, द्वितीयः, प्रथमः किं? भवन्तः एवं स्मरन्तु। क च ट त प प्रथमः वर्णः, ख छ ठ थ फ द्वितीयवर्णः वर्गस्य, ज ग ज ड द ब इति तृतीयवर्णः, घ झ ढ ध भ
इति चतुर्थः वर्णः। एते सर्वेपि झल् इति कथनेन आगच्छन्ति इति स्मरन्तु। प्लस श ह। Those who are, again this was for some new people. Okay, I will continue now. हल् इति कथनेन वर्गस्य चतुर्थः, वर्गस्य तृतीयः, वर्गस्य द्वितीयः, वर्गस्य प्रथमः। अधुना क्रमे किमर्थं भिन्नता? यतोहि सूत्रेषु प्रथमतया झबगडदश् इति चतुर्थः दीयते, जबगडदश् इति तृतीयः दीयते, ततः खपचटत चटतौ कपय इति द्वितीयः प्रथमः। तद्भवन्तः एकवारं माहेश्वरसूत्राणि पश्यन्तु। Okay, now how this makara has come from monuswara, from this sutra? This makara continues in this sutra also. This anuvritti comes into this sutra also. So it becomes whole sutrartha becomes nasya nama nakarasya, masya nama makarasya, kidrushasya nakarasya, kidrushasya makarasya, apadantasya. It should not have pada saudhnya. Even apadanta nakara, apadanta makara will change into anuswara when it is followed by jhal pratyahar. For example, let's see now more explanation. Apadantasya, it should not be pada. And if there is a apadanta shabda ending with either na or ma, okay, then it will change into anuswara. Anuswara again prathama vibhakti ekvachanam. So whenever there is a prathama, it would be adesha. Okay. Where it is going to happen? In the place of nakara and makara. Okay. When nimittam is jhali, jhal pratyahar यदि अग्रे वर्ते, नाम जल प्रत्याहारस्थ कश्चन वर्णः यदि अग्रे भवति चेत् नकारस्य तथा मकारस्य स्थाने अनुस्वारः आदेशरूपेण भवति। उदाहरणं किं पश्यामः अधुना। एतत्तु तदेव अपदान्त इति फोकस कर्तव्यः। अत्र अपदान्त यदि नकारः अस्ति, मकारः अस्ति, तस्य अनन्तरं यदि झल् प्रत्याहारस्थ कश्चन वर्णः भवति तत्र अनुस्वारः कर्तव्यः। उदाहरणं किं? यशांसि, वस्तुतः यशस् इति प्रातिपदिकं, तत्र परिवर्तनं सर्वं प्रयोगादिकं सुबन्तेषु वयं पठामः एव। तत्र बहुवचनस्य प्रथमा विभक्ति बहुवचनस्य, द्वितीया विभक्ति बहुवचनस्य सि इति प्रत्ययः भवति। कथं भवति तत् प्रकरणेषु पठिष्यते एव। तत्र यदा अयं प्रत्ययः ऐड करिष्यते तदा अस्य सम्पूर्णस्य पदस्य यशांसि इति पदस्य पदसंज्ञा भविष्यति। When we add this subanta pratyayas, then ultimately this padam, this word is going to get a pada saudhya. Before adding, this doesn't have pada saudhya. Okay, before adding C, this word, yashan word, does not have pada saudhya. So it is apadanta. If there is a apadanta word ending with either nakara or makara, if that is followed by झल प्रत्याहार, झल नाम किं? चतुर्थः, द्वितीयः, तत्सर्वं स्मर्तव्यं। प्रथमः, द्वितीयः, चतुर्थः, तृतीयः, चतुर्थः, तथा श ष स ह। अत्र श ष सकारः वर्तते, झल प्रत्याहारे आगच्छति, निमित्तं प्राप्तम् इति कृत्वा तस्य नकारस्य किं भविष्यति? अनुस्वारः भविष्यति। एतावता स्पष्टं? यदि अपदान्तः कश्चन शब्दः, तस्य अन्ते यदि नकारः अथवा मकारः वर्तते, तस्य अनन्तरं यदि झल् प्रत्याहारस्थ कश्चन वर्णः भवति चेत् तस्य नकारस्य मकारस्य अनुस्वारः भवति। तदेव अत्र स्पष्टीकृतम्। अस्तु, अन्यदुदाहरणम्। आक्रम, वस्तुतः क्रम इति धातु तत्र आ उपसर्गपूर्वक भवति। तत्र स्य इति लृट् लकारस्य प्रत्ययः भवति, स्यतासि लृलुटोः इति सूत्रेण। तथा आत्मनेपदिनः प्रत्ययाः तत्र अनुवर्तन्ते। स्यते इति आक्रम प्लस स्यते इति लट् लकारान्त तत्र रूपस्थिति वर्तते। बिफोर एडिंग दिस ते आत्मनेपदी प्रत्ययाः, तिगंत प्रत्ययाः, दिस क्रम और आक्रम वर्ड डज नॉट हैव पदसंज्ञा, सो इट इज अपदान्त। अपदान्त, अपदान्तः नकार नास्ति किन्तु मकारः अस्ति। अपदान्त मकारः यदि भवति,
अपदान्त यदि मकारः अस्ति अत्र अस्ति तस्य अनन्तरं यदि झलि वर्तते, झल् प्रत्याहारस्थ कश्चन वर्णः वर्तते स इति पुनः झल् प्रत्याहारस्थ एव वर्णः इति कृत्वा तस्य मकारस्य अनुस्वारः भवति। तेन अन्तिमं रूपं भवति आक्रम्स्यते इति। आक्रमणं करिष्यते तैः इति अर्थः। ते आक्रमणं करिष्यन्ति अथवा टू क्रॉस ओवर देर इज अनदर मीनिंग बट आक्रम्स्यते, सो दिस वाज अनदर उदाहरणम्। अधुना प्रश्नः तैः उपस्थाप्यते। दिस इज कॉल्ड दलकृत्यम। दलकृत्यम मीन्स व्हाट? सो यू आर पुटिंग अ पर्टिकुलर सूत्र लाइक नश्चा पदान्तस्य झलि। इन प्रीवियस सूत्र यू हैव पुट मोनुस्वारः नाम हलि परे सति तत्र मकारस्य अनुस्वारः भवति। इन प्रीवियस सूत्र यू पुट हल, इन दिस सूत्र you are putting jhal. Why you are changing? That would be the question. Jhali kim? Why you are putting jhali? Why you are not continuing with hali? That is the question. Okay, so now they are giving the answer. If we do not put hal pratyaya, if we do not put jhal, kshamyatamah, jhal in this sutra, then what will happen? Actually we have to make a manyate form ultimately. Okay, if we do not put hal pratyahar, then what will happen? If we put hal pratyam, jhal और hal में थोड़ा confusion हो रहा है हाँ. If we do not put jhal pratyahar in this sutra, or if we keep hal pratyahar here, then what will happen? There is a word man plus yate. This is कर्मणि यकारः वर्तते प्लस ते इति आत्मनेपदी प्रत्ययः और मन इति धातु यकार वर्तते एव लट् लकारे अपि परस्मैपदे अपि आत्मनेपदे अपि। तत्र मन अस्य पदसंज्ञा कदा भविष्यति? यदि एते प्रत्ययाः तेन सह ऐड क्रियन्ते, अन्ते गत्वा तस्य पदसंज्ञा भवति। अधुना तस्य पदसंज्ञा नास्ति, अपदान्तः नकारः वर्तते। दिस इज अपदान्त वर्ड एंड एंडिंग विथ नकार, करेक्ट? इट इज फॉलोड बाय यकार एंड इफ वी कीप हियर हल मीन्स व्हाट? ऑल व्यंजनस, ऑल कॉन्सोनेंट्स, then what will happen? This nakara will change into anuswara and it will become mamyate. It will be a correct form, not correct form, incorrect form. Okay, ashuddha prayoga. But to remove that kind of such prayogas, we need to put jhal pratyahar. When we put jhal, in jhal yakara is not counted. Okay, so haya, varat, lan, yamangananam are not counted in this. From jabay, ghadadash, jabagadadash, those letters comes. So yakara is not counted in jhal pratyahara. So why jhal is there? Because we wanted to make a ultimate form manyate. That's why we are putting hal pratyahara in this sutra. If we do not put, then it will change into anuswara, and we don't want to make anuswara of this nakara. Okay, so that is the condition. So that is dalakritya. Why we put jhal? So this is the reason we wanted to make ultimate manyate form. We do not want, or anishtam rupam mam yate iti asit, tad anishta rupa varanaय अस्माभिः झल इति प्रत्याहार सूत्रे स्थापितः। झलि इति पदम सूत्रे स्थापितम्। स्पष्टम्? अग्रे सरामि वा? अधुना सम्यक्तया ज्ञायन्तु। मया सूत्रद्वयं पाठितं। प्रथमं सूत्रमासीत् मोनुस्वारः। मोनुस्वार इति सूत्रं कदा भवति? यदा पदान्ते, पदस्य अन्ते मकारः भवति तदा। पदान्त इति मुख्य पदमत्र, पदान्त इति मुख्य शब्दः। अपरे सूत्रे नाम नश्चापदान्तस्य झलि अत्र अपदान्तयः नकारः, अपदान्त यदि मकारः चेत् तत्र अनुस्वारः भवति।
उभयत्र भेदः पदान्त अपदान्तयोः तस्यैव आधारेण सूत्रद्वयम् अधुना आगमिष्यन्ति। पश्यन्तु। अनुस्वारस्य ययि परसवर्णः। अधुना सूत्रार्थ तत्र लघुसिद्धान्तकौमुदी एवं लिखितं वर्तते। स्पष्टं। स्पष्टं नाम किं? सूत्रार्थः स्पष्टः अस्ति। कथं? तत्र स्थानिः अपि प्रदत्तः, आदेशः अपि प्रदत्तः, निमित्तम् अपि प्रदत्तं। किं किं निमित्तम् अस्ति अत्र? निमित्तं किम्? आदेशः कः, तथा स्थानि कः? सूत्रं दृष्ट्वा भवन्तः वक्तुं शक्नुवन्ति। अन्म्यूट् कृत्वा वदन्तु। सरलम् अतीव सरलम् अधुना। Anuswara is Prathama, Yayi is Saptami. So Anuswara followed by Yayi will become Parsavarna. Again, Anuswarasya Shashtyanta Oh, Padam. Anuswarasya, sorry, that's Shashti. Anuswarasya Shashti. Not Prathama, sorry. Sorry, Parsavarna is Prathama. Parasavarna is Prathama Vibhaktanta Padam. So whenever there is a that will be the Prathama Padam, Adesh. that would be Adesha, correct. Whenever there is a Shashti Vibhaktantam Padam, that would be That's Sthani. Sthani. And whatever there is a Saptamyanta Padam, that would be Nimitta. Now based on this sutra, you can make a sutrartha. Yadi अनुस्वारः तत्र वर्तते, अनुस्वारद्वेधा कृतं, पदान्ते अपि अस्माभिः अनुस्वारः कृतः बाय मोनुस्वारः, अपदान्ते अपि अस्माभिः अनुस्वारः कृतः बाय नश्चापदान्तस्य झलि. Now that anuswara is going to change into parasavarna, but when that anuswara is followed by nyaya pratyahar. Yaya pratyahar means what? Starting with ya, ending with ya. So now how many letters are covered in this pratyahara? We have to give up sh, sa and ha. That's it. Right? All consonants rather than sh, sa and ha. Got it? Am I right? Yes, finally, yes. Okay. So that anuswara is going to change into parasavarna. Parasavarna naam kim? Now let's understand. This is there is no anuvratti. This is spashtam iti kathitam acharyaihi. Astu. अनुस्वारस्य षष्ठी एकवचनं, परसवर्ण प्रथमान्त एकवचनं, ययि इति सप्तम्यन्तम्. अस्तु. तत्र अनुस्वारः यदि वर्तते, अनुस्वारस्य अनन्तरं यय प्रत्याहारस्थ नाम किम्? Any consonant rather than sh, sa, ha. Okay, then what will happen? That anuswara will change into parasavarna. For example, sham plus ta. Let's consider that there was a makara, shan athva sham, that has changed by nascha padantasya jali, it has changed into anuswara. Then what will happen? That anuswara will change into parasavarna. Now, para means what? Next. What is next word? What is next consonant? Here in this example there is a ta. Anuswara is followed by ta. Correct? Does ta come in yaya pratyahara? Yes. Rather than sh, sa, ha, all consonants are covered. So takara is included in there. So this anuswara has to change into parasavarna. Anuswarasya sthanam kim? Nasika anuswarasya. Yamanganananam nasika cha. So we have to find the तो ऐसा आदेश करना है जिनका स्थान समान है. तो अनुस्वार के जगह पे यदि आदेश करेंगे तो त वर्ग का जो अनुनासिक होगा या नासिका जिसका स्थान होगा वही होगा, क्योंकि
स्थान साम्य होना चाहिए। मकार का क्या स्थान होता है, अनुस्वार का क्या स्थान होता है? नासिका अनुस्वारस्य नासिका इति स्थानम। तथैव यमङ्गननानां नासिका च तेन किं नकारस्य अपि नासिका इति कृत्वा तत्र किं मकार अनुस्वारस्य स्थाने न इति आदेशः भवति। शान्तः विसर्ग इज मिसिंग बट यू कैन पुट शान्तः इति उदाहरणं। हाँ, अवगतम्। अधुना भवन्तः प्रक्ष्यन्ति यवर तेषां कृते अपि परसवर्णः भवति वा? आम्, तत्र उक्तमासीत् संज्ञाप्रकारे यवल परे यवला वा। य वस्तुतः अत्र मया हलन्तं न लिखितम्, अत्र हलन्तं स्यात्। हाँ, हलन्त इति लेखनीयम्। अत्र अवगच्छन्तु, अत्र हलन्त यकार प्लस बिंदी हलन्त वकार, बिकॉज दे आर कॉन्सोनेंट, दे आर नॉट अलोंग विथ किम स्वर, so that's how you have to make it. I will make it later, understand. Okay, this sutra is clear. That was one example. Another example they are giving, there is a particular dhatu kapi, kapi dhatu, then because of some sutras it will get numagama. What is agama etc, we are going to see. Just understand, it will become kanpa, kanpa, num agama will happen, it will become kanpa plus ate pratyayaha, atmanepadi pratyayaha. Then what happens, this is apadanta, it will change into anuswara. If it changes into anuswara, this will look like kampate, right? Then this anuswara will change into parasavarna by anuswarasya yai parasavarnaha. By this sutra, this anuswara is changing into ma. So numa vastutah there was a form kap, numagama happened, it will become kan plus ate pratyayah, it will become kampate, and ultimately that anuswara is changing into makara by anuswarasya yai parasavarnaha. Simple, right? Same. Shantah was same, kampati is same. Now next last udharanam of this anuswara, वापदान्तस्य. हाँ, अत्र मूनुस्वारः इति सूत्रं स्मर्तव्यं. पदान्तस्य अनुस्वारस्य वा परसवर्णः, अत्रापि स्पष्टं स्यात्. षष्ठीविभक्त्यन्तं पदं किं? पदान्तस्य अनुस्वारस्य. यदि पदस्य अन्ते अनुस्वारः भवति, इफ द अनुस्वार is found at the end of pada, then what will happen? It will change into parasavarna. For example, let's see, this is spashtam va iti avyayam, parasavarna is prathamanta padam. Padanta says continuing in from previous sutram, नश्चा पदान्तस्य मोनुस्वारः इत्यस्मात् पदात् मान्तस्य पदस्य तस्मात् अनुवर्तते. आदेशरूपेण किम्? अस्य अनुस्वारस्य स्थाने परसवर्णः भवति. उदाहरणं किं पश्यामः? अहं गच्छामि. अहं गच्छामि. What would happen to this makara? Makara will change into anuswar by which sutra? नश्चा पदान्तस्य झलि और मोनुस्वारः. मोनुस्वारः. Because aham asmat sarvanam, if we see, prathama vibhakyantam rupam will be aham avam vayam. So aham is getting pada saujnya because it is ending with subanta. Padanta makarasya anuswarah bhavati kada hal pare sati. अत्र हल आसीत् इति कृत्वा तस्य अनुस्वारः कृतः, अहम् इति अनुस्वारः अभूत्. अधुना तस्य एव अनुस्वारस्य परसवर्णः भवति. परवर्णः कः? गकारः. गकार नाम गकार कस्मिन् वर्गे आगच्छति? क वर्गे. क ख ग घ ङ. क वर्गस्य अनुनासिकः कः? क ख ग घ ङ. अत्र अनुस्वारस्य स्थाने वा नाम विकल्पेन परसवर्णः भवति. यस्मिन् पक्षे परसवर्ण भवति तथा अहं गच्छामि इति यत्र पारायणं क्रियते, गीतापरिवारीयजनाः जानन्ति एव अहं गच्छामि इति. अन्यथा किं?
यत्र परसवर्णः न क्रियते तत्र अहं गच्छामि विथ अनुस्वार यू विल फाइंड. लेट मी राइट डाउन दैट आल्सो. Okay, I will write. Another example. Aham dadami. Again similar condition. If the word ending with makara followed by hal, that makara will change into anuswara by monuswara. Aham dadami. It will look like that. And if there is a anuswara followed by yai or whatever, any consonant, it will change into parasavarna. So here aham dadami, what would be the ultimate form along with parasavarna? Ahan dadami. No, Aham ahan dadami. The ta takar, da da. ta groups the nasika. Correct. Next example you can explain me. Someone else. Now simple na. Become nasal here. So yakara, makara is following yakara. So that anuswara will change into parasavarna. So what is the parasavarna of yakara? Obviously yavala pare yavalava nya ma la एतेषाम् अनुनासिकः वर्णः अपि भवति इति कृत्वा तत्र अनुनासिकः ञ इति भवति. एकस्मिन् पक्षे एवं यः एवं यः इति अपि. अपरम् उदाहरणं संवादः इति. अस्तु, तर्हि अत्र चत्वारि सूत्राणि अस्माभिः दृष्टानि. भवन्तः अवगतवन्तः इति अहं मत्वा अस्य अनुस्वारप्रकरणस्य समाप्तिं करोमि. किञ्चित् संक्षेपेण पुनः सर्वम् अत्र स्थापयामि. पश्यन्तु, अत्र अपदान्त तथा पदान्त इति मुख्यम्. अपदान्ते किं किं भवति कार्यं तत्र स्मर्तव्यं. यत्र यत्र अपदान्त भवति तत्र प्रथमं सूत्रम् आयाति नश्चापदान्तस्य झलि. तस्य अपदान्तस्य मकारस्य अथवा नकारस्य यदा अनुस्वारः भवति तदा तत्र अनुस्वारस्य ययि परसवर्ण इत्यनेन सूत्रेण परसवर्णः भवति, नित्यं भवति. करेक्ट इति एकं प्रकारं. सूत्राणि अत्र स्थापितानि कलर् मध्ये. नकारस्य मकारस्य अनेन सूत्रेण तदेव सूत्रार्थः वर्णितः. नकारस्य मकारस्य अनेन सूत्रेण नश्चापदान्तस्य झलि सूत्रेण अनुस्वारः भवति. कदा? झलि परे सति. तथैव ययि परे नित्यं परसवर्णः भवति. यदि यय् प्रत्याहार अग्रे भवति अनुस्वारस्य अग्रे तदा परसवर्णः कर्तव्यः. यदि अग्रे भवद्भिः अनुस्वारः कृतः, अनुस्वारात् परे यदि यय् प्रत्याहारस्थ कश्चन वर्णः भवति तु नित्य अनुस्वारः नित्यपरसवर्णः कर्तव्यं. यदि भवन्तः अनुस्वारम् एव स्थापयन्ति चेत् अशुद्धं रूपं भवति, असाधु रूपं भवति. यदा यदा अपदान्त रूपं किमपि वर्तते तत्र यदि अनुस्वारं न कुर्वन्ति यय् प्रत्याहारे परे सति तदा तद् अशुद्धं रूपं. तत् स्मर्तव्यम्. ओके, नाउ पदान्ते. पदान्ते सूत्रद्वयं कार्यं करोति. मोनुस्वारः पदस्य यन्ति यदि मकारः तस्य अनुस्वारः भवति. अनुस्वारात् यदि किमपि वर्णः हल् वर्णः अग्रे भवति चेत् तत्र विकल्पेन भवति. यदि भवतः इच्छा, भवतः विवक्षा वर्तते चेत् कुर्वन्तु, नो चेत् तथैव स्थापयन्तु. परसवर्ण कर्तव्यः वा न कर्तव्यः इति विवक्षा कर्तृः भवति. कदा? अस्मिन् प्रकारे. अत्र तु नित्यं परसवर्णः कर्तव्यः, अत्र तु विवक्षा वर्तते. उदाहरणं किं? गृहं गच्छामि, गृहं गच्छामि वक्तुं शक्यते. अवगतम्? अत्र ययि विकल्पेन अत्र कर्तुं शक्यते. ययि प्रत्याहारः भवति नाम किं? वा पदान्तस्य इति उक्तत्वात् विकल्पेन. अत्र तु ययि प्रत्यये परे सति अनुस्वारयुक्तं रूपं अत्र साधुः एवं वक्तव्यं किञ्चित्.
अस्तु, एतत् स्पष्टं? किमपि प्रष्टव्यमस्ति चेत् अद्य पृच्छन्तु।